सर्वेभ्यो नमस्कारः। श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादशङ्करं लोकशङ्करं। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरि नारायणे नमोऽस्तुते। 45तमः श्लोकः। अरालैः स्वाभाव्यादलिकलभः सश्रीभिरलकैः परीतं ते वक्त्रं परिहसति पङ्केरुहरुचिं दरस्मेरे यस्मिन् दशनरुचिकिञ्जल्करुचिरे सुगन्धौ मान्द्यन्ति स्मरदहनचक्षुर्मधुलिह। पदच्छेदः। अरालैः स्वाभाव्यात् अलिकलभः सश्रीभिः अलकैः परीतं ते वक्त्रं परिहसति पङ्केरुहरुचिं दरस्मेरे यस्मिन् दशनरुचिकिञ्जल्करुचिरे सुगन्धौ मान्द्यन्ति स्मरदहनचक्षुर्मधुलिहः। अन्वयः। हे भगवति, स्वाभाव्यात् अरालैः अलिकलभः सश्रीभिः अलकैः परीतं ते वक्त्रं पङ्केरुहरुचिं परिहसति दरस्मेरे दशनरुचिकिञ्जल्करुचिरे सुगन्धौ यस्मिन् स्मरदहनचक्षुर्मधुलिहः मान्द्यन्ति। अथ भवान्याः वदनं वर्णयति। हे भगवति, ते वक्त्रं पङ्केरुहरुचिं परिहसति। तव वदनं पङ्कजशोभां परिहसति। कीदृशं ते वक्त्रं? स्वाभाव्यात् अरालैः अलिकलभः सश्रीभिः अलकैः परीतं ते वक्त्रम्। अलकैः, अलकः अलति भूषयति मुखं। कुटिलकुन्तलः अलकैः चूर्णकुन्तलैः ललाटस्थ छिन्नाग्रैः कुटिलकेशैः परीतं, परितः इतं परीतं व्याप्तं परिवेष्टितम् अलकैः परीतं ते तव भगवत्याः वक्त्रं वदनम् आस्यम्। कीदृशैः अलकैः परीतं? स्वाभाव्यात् अरालैः, स्वभावतः सहजतया अरालैः कुटिलैः वक्रैः। अद्यत्वे कृत्रिमरीत्या केशान् वक्रीकुर्वन्ति ननु, परन्तु देव्याः स्वाभाव्यात् अरालैः अलकैः अलिकलभः सश्रीभिः अलकैः। अलिः भ्रमरः, द्विरेफ पुष्पलिट् भृङ्ग षट्पद भ्रमरालयः इति अमरे नामानि। अलीनां भ्रमराणां कलभैः पोतकैः बालकैः सश्रीभिः समानाभैः श्यामवर्णत्वात्। समाना श्रीः शोभा येषां तैः बालभृङ्गसमानकान्तिभिः। स्वाभाव्यात् अरालैः अलिकलभः सश्रीभिः अलकैः परीतं ते वक्त्रं पङ्केरुहरुचिं परिहसति। पङ्केरुहरुचिं, पङ्केरुहस्य कमलस्य रुचिं सौभाग्यं शोभां। पङ्के कर्दमात् रोहति इति पङ्केरुहं पद्मं। पङ्केरुहरुचिं कमलश्रियं परिहसति उपहसति विडम्बयति। तत्तुल्यं न भवतीत्यर्थः। तव वदनं कमलशोभां तुच्छीकरोति तिरस्करोति। कमलपुष्पं परितः भ्रमराः सन्ति। अत्र देव्याः मुखकमलं परितः भ्रमरवत् श्यामाः अलकाः सन्ति। तैः अलकैः शोभमानं वदनं कमलश्रियं तुच्छीकरोति इति भावः। अग्रे उच्यते स्मरारि नेत्रमधुकरोन्मादकम् अस्ति देव्याः वक्त्रम् इति। दग्ध मदनस्य महादेवस्य परमयोगीश्वरस्यापि चक्षुंषि उन्माद्यन्ति। कुत्र इति पश्यामः।
दरस्मेरे दरम् ईषत् स्मेरः विकासः यस्य तादृशे यस्मिन् मन्दहसिते देव्याः ईषत् हासोन्मेषे दशनरुचि किञ्जल्करुचिरे दशनानां दन्तानां रुचयः दीप्तयः एव किञ्जल्काः केसराणि तैः रुचिरे सुभगे दन्तपङ्क्तीनां कान्तिः एव पद्मकेसराणि तैः मनोहरे सुन्दरे तथा सुगन्धौ सुपद्मगन्धौ शोभनगन्धके सौरभशालिनि कर्पूरवीटिकामोद समाकर्ष दिगन्तरा इति ललितासहस्रनामस्तोत्रे परिमलविषये नाम सुगन्धो यस्मिन् यस्मिन् वदनकमले मुखपद्मे देदीप्यमान दन्तकेसरकमनीये वदनकमले उक्तकमलधर्मविशिष्टे वदने दिव्याः एतादृशे सुन्दरमुखकमले तत्र स्मर दहनचक्षुर्मधुलिहः मान्द्यन्ति स्मरः कामदेवः स्मरस्य दहनः नाशकः हरः शिवः स्मरदहनस्य स्मरारेः ईश्वरस्य शिवस्य चक्षूंषि नेत्राणि एव मधुलिहः भ्रमराः मदनारि नेत्र मधुकराः मधु लिहन्ति आस्वादयन्ति त्यक्तविषयाभिलाषस्य शिवस्य नेत्राणि अपि मान्द्यन्ति मान्द्यन्ति नन्दन्ति हृष्यन्ति उन्माद्यन्ति मत्ताः भवन्ति सौन्दर्यमधु पीत्वा मत्ताः भवन्ति आनन्दम् अनुभवन्ति यः स्मरदहनः मदनमारकः तस्यापि दृष्टयः अत्र देव्याः मुखे मान्द्यन्ति जितमदनस्यापि रुद्रस्य ईक्षणाभिलाषोत्पादनं भवति इति महाश्चर्यम् वदनसौन्दर्यदर्शनं स्मरदहनस्यापि मादनहेतुः भवति चेत् किमु वक्तव्यं त्वत् वदनसौन्दर्यस्वरूपमिति भावः अनेन देवीमुखस्य अलौकिकत्वं सर्वलोकातिशायि सौन्दर्यं व्यञ्ज्यते मन्दस्मितप्रभापूरमज्जत्कामेशमानसा इति नाम प्रसिद्धम् कुमारसम्भवतः इदं पद्यमपि स्मरामः हरस्तु किञ्चित् परिलुप्तधैर्यः चन्द्रोदयारम्भ इवाम्बुराशिः उमामुखे बिम्बफलाधरोष्ठे व्यापारयामास विलोचनानि हरः तु चन्द्रोदयारम्भे अम्बुराशिः इव किञ्चित् परिलुप्तधैर्यः सन् बिम्बफलाधरोष्ठे उमामुखे विलोचनानि व्यापारयामास इति कालिदासवर्णनम् अरालैः स्वाभाव्यादलिकलभः श्रीभिरलकैः परीतं ते वक्त्रं परिहसति पङ्केरुहरुचिं दरस्मेरे यस्मिन् दशनरुचिकिञ्जल्करुचिरे सुगन्धौ मान्द्यन्ति स्मरदहनचक्षुर्मधुलिहः ॐ सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्तिः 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 हरिः ॐ श्रीगुरुभ्यो नमः हरिः ॐ धन्यवादः।